सर्वेभ्यो नमो नमः। भारतस्य संविधान उद्देशिका। वयं भारतस्य जनाः भारतं सम्पूर्णप्रभुत्वसम्पन्नं समाजवादिनं सम्प्रदायनिरपेक्षं लोकतन्त्रात्मकं गणराज्यं विधातुं तस्य संस्थान नागरिकाश्च सामाजिकम् आर्थिकं राजनीतिकं च न्यायं विचारस्य अभिव्यक्तये आस्थाया धर्मस्य उपासनायाश्च स्वतन्त्रतां प्रतिष्ठाया अवसरस्य च समतां प्रापयितुं येषु सर्वेषु च व्यक्तिगौरवस्य राष्ट्रस्य एकताया अखण्डतायाश्च निश्चायिकां बन्धुतां वर्धयितुं दृढसङ्कल्पा अस्याम् अस्मदीयायां संविधानसभायाम् अद्य क्रिस्तीये नवचत्वारिंशदधिकं नवदशशतं तमे वर्षे नवम्बर् मासस्य षड्विंशतिः तमे दिनाङ्के षडधिकं द्विसहस्रतमे विक्रमसंवत्सरे मार्गशीर्षे शुक्लपक्षे सप्तम्यां तिथौ एतेनिदं संविधानम् अङ्गीकृतम् अभिनियमितम् आत्मार्पितं च तमे। धन्यवादः।